श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डं त्रयोदशाधिकशततमः सर्गः। वसिष्ठादिभिः समम् अयोध्यां प्रति निवृत्तो भरतो अन्तरा भरद्वाजम् अभिवाद्य चित्रकूटवृत्तवृत्तान्तं निवेद्यन् अनुलब्ध रामपादुका पादुकद्वयं निवेद्याग्रे प्रवृत्तः परिजनयुतो गङ्गायमुने उत्तीर्य शृङ्गवेरतः प्रातिष्ठन् दृष्टायोध्यः सुमन्त्रं प्रति तस्याः कान्तिराहित्यं दर्शयति। ततः शिरसि कृत्वा तु पादुके भरतस्तदा आरुरोह रथं हृष्टः शत्रुघ्न सहितस्तदा वसिष्ठो वामदेवश्च जाबालिश्च दृढव्रतः अग्रतः प्रययुः सर्वे मन्त्रिणो मन्त्रपूजिताः मन्दाकिनीं नदीं रम्यां प्राङ्मुखास्ते ययुत्स्तदा प्रदक्षिणं च कुर्वाणश्चित्रकूटं महागिरिं पश्यन् धातु सहस्राणि रम्याणि विविधानि च प्रययौ तस्य पार्श्वेण ससैन्यो भरतस्तदा अधूरा चित्रकूटस्य ददर्श भरतस्तदा आश्रमं यत्र न यत्र स मुनिर् भरद्वाजः कृतालयः सतमाश्रममागम्य भरद्वाजस्य वीर्यवान् अवतीर्य रथात् पादौ ववन्दे कुलनन्दनः ततो हृष्टो भरद्वाजो भरतं वाक्यमब्रवीत् अपि कृत्यं कृतं तात रामेण च समागतम् एवमुक्तः स तु ततो भरद्वाजेन धीमता प्रत्युवाच भरद्वाजं भरतो धर्मवत्सलः याच्यमानो गुरुणा मया च दृढविक्रमः स याच्यमानो गुरुणा मया च दृढविक्रमः राघवः परमप्रीतो वसिष्ठं वाक्यमब्रवीत् पितुः प्रतिज्ञां तामेव पालयिष्यामि तत्त्वतः चतुर्दश हि वर्षाणि या प्रतिज्ञा पितुर्मम एवमुक्तो महाप्राज्ञो वसिष्ठः प्रत्युवाचः वाक्यज्ञो वाक्यकुशलं राघवं वचन महत् एते प्रयच्छ संहृष्टः पादुके हेमभूषिते अयोध्यायां महाप्राज्ञ योगक्षेमकरो भव एवमुक्तो वसिष्ठेन राघवः प्राङ्मुखः स्थितः पादुके हेम विक्रेते विकृते मम राज्यायते ददौ निवृत्ता अहम् अनुज्ञातो रामेण सुमहात्मना अयोध्यामेव गच्छामि गृहीत्वा पादुके शुभे एतत् श्रुत्वा शुभं वाक्यं भरतस्य महात्मनः भरद्वाजः शुभतरं मुनिर्वाक्यमुदाहरत् नैतात् चित्रं नरव्याघ्रे शीलवृत्ता विदाम्बरे यदार्यं त्वयि तिष्ठेत्तु निम्नोत्स्पृष्टमिवोदकम् अनृणः स महाबाहुः पिता दशरथस्तत तव यस्य त्वमीदृशः पुत्रो धर्मात्मा धर्मवत्सलः संऋषिं तु महाप्राज्ञम् उक्तवाक्यं कृताञ्जलिः आमन्त्रयितुमारेभे चरणावुपगृह्य च ततः प्रदक्षिणं कृत्वा भरद्वाजं पुनः पुनः भरतस्तु ययौ श्रीमान् अयोध्यां सह मन्त्रिभिः यानैश्च शकटैश्चैव हयैर्नागैश्च सा च मूः मुनिर्निवृता विस्तीर्णा भरतस्यानुयायिनी ततस्ते यमुनां दिव्यां नदीं तीर्त्वोमि मालिनीं ददृशुस्तां पुनः सर्वे गङ्गां शिवजलां नदीं
ताम्रम्यजलसम्पूर्णां सन्तीर्य सह बान्धवः शृङ्गवेरपुरं रम्यं प्रविवेश स सैनिकः शृङ्गवेरपुरात् भूय अयोध्यां सन्ददर्शः अयोध्यां तु तदा वृद्धा पित्रा भ्रात्रा विवर्जितां भरतो दुःखसन्तप्तः सारथिं छेदमब्रवीत् सारते पश्य विद्वस्ता अयोध्या न प्रकाशते निराकारा निरानन्दा दीना प्रतिहतस्त्वना इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे त्रयोदशाधिक शततमः सर्गः।